अभिवादये अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षे नीति आयोगस्य प्रशासकीयपरिषदः उपवेशनमद्य। 47-द्विसहस्रतमपरं विकसितभारतम् इति विषयकेन्द्रितं भवेत् उपवेशनम्। भाजपा दल शासित राज्यानां मुख्यमन्त्रिभिः सह प्रधानमन्त्री नरेन्द्र मोदी कुर्यात् उपवेशनम्। उपवेशने सम्मिलितुं राज्येभ्यः दिल्लीम् आगताः मुख्यमन्त्रिणः। मिसाइल मैन इत्येवं ख्यातिं गतस्य पूर्वराष्ट्रपतेः डॉक्टर एपीजे अब्दुल कलामस्य नवमपुण्यतिथौ कृतज्ञराष्ट्रं तं स्मरति। देशे श्रद्धाञ्जलिसभानाम् आयोजनम्। पेरिस ओलंपिक प्रतियोगितानां भव्यारम्भः। प्रथमदिवसे बैडमिंटन, लक्ष्यभेद, मुष्टामुष्टि, हॉकी, टेबल टेनिस आदि क्रीडासु भारतीय क्रीडकाः भव्यं प्रदर्शनं कर्तुम् आतुराः। भारत श्रीलंका दलयोः T20 स्पर्धा श्रृंखलायाः अद्य प्रभृति आरम्भः। गौतम गंभीरस्य प्रशिक्षणे सूर्यकुमार यादवस्य च दलनायकत्वे क्रीडिष्यते प्रथमस्पर्धा। विमेन्स एशिया चषक प्रतियोगितायाः निर्णायके द्वन्द्वे भारत श्रीलंका दलयोः भवेत् अद्य स्पर्धा। द्वितीयोपान्त्यचक्रे श्रीलंका दलेन पाकिस्तान दलं 3 स्तोभैः पराजितम्। अथ वार्ताः विशदय। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षे नवदिल्ल्याः राष्ट्रपतिभवनस्य सांस्कृतिके केन्द्रे नीति आयोगस्य प्रशासकीयपरिषदः अद्य उपवेशनम् आयोज्येत। 47-द्विसहस्रतमपरं विकसितभारतम् इति विषयकेन्द्रितम् उपवेशनमेतत् भवेत्। ह्यः एव कारगिल विजय दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी हुतिङ्गतेभ्यः भारतीयवीरेभ्यः श्रद्धाञ्जलिं समर्पितवान्। द्रास क्षेत्रे निर्मिते कारगिल युद्धस्मारकस्थले असौ पुष्पचक्रम् अभ्यर्पितवान्। द्रास, बटालिक, कारगिल, तुर्तुक इत्येतेषां क्षेत्राणां पर्वतेषु अवैधरूपेण प्रविष्टाः आक्रान्तारः पाकिस्तानसैनिकाः 25 वर्षपूर्वमेव अन्ततः भारतीयसेनासमक्षम् आत्मसमर्पणं कर्तुं विवशाः भूताः आसन्। 99-1990तमे वर्षे भारतस्य वीरसैनिकाः रणकौशलेन, अदम्यसाहसेन, शौर्येण च तान् पराजितवन्तः आसन्। 84 दिवसेभ्यः पश्चात् 99-1990तमस्य वर्षस्य जुलै मासस्य 26 दिनाङ्के भारतेन तत्सम्पूर्णं क्षेत्रं शत्रुभ्यः मुक्तम् इति घोषितमासीत्। एवं तत्समये पुनरपि पाकिस्तानं भारतीयसैनिकैः पराजितमासीत्। प्रधानमन्त्री नरेन्द्र मोदी तावत् पाकिस्तानेन प्रायोजितायाः आतङ्कवादनीतेः विरुद्धं पुनः सञ्चेतनापुरस्सरम् उक्तवान् यत् भारतं यथायोग्यम् उत्तरं प्रदातुं सर्वथा क्षमते सज्जं च अस्ति इति। 25तमे कारगिल विजय दिवसावसरे रक्षामन्त्री राजनाथ सिंह अपि दिल्ल्याः राष्ट्रियसमरस्मारकस्थले कारगिल युद्धे हुतिङ्गतेभ्यः वीरनायकेभ्यः श्रद्धाञ्जलिम् अभ्यर्पितवान्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अपि कारगिल विजय दिवसावसरे ह्यः लखनऊ स्थितायां कारगिल स्मृतिवाटिकायां हुतिङ्गतवीरभटानां प्रतिमाः आलक्ष्य श्रद्धाञ्जलिं समर्पितवान्। तत्र आयोजिते रजतजयन्त्युत्सवे असौ उक्तवान् यत् वीरसैनिकानां युद्धगतं हौतात्म्यम् अहं सश्रद्धं स्मरामीति। तेन उक्तं यत् कारगिलक्षेत्रं पाकिस्तानेन अवैधरीत्या आधीनं कृतमासीत्, परं भारतेन पाकिस्तानाय तदा यथोचितम् उत्तरं प्रदाय विजयः अधिगतः आसीत्। अथ च पाकिस्तानस्य आतङ्कवादसम्पोषणनीतिः अपि विश्वसमक्षं सप्रमाणं प्रकाशितमासीत्। असम राज्यस्य चराइदेव जनपदस्थितानि अहोम युगस्य मोइदम इत्येतत् स्थलानि यूनेस्को संस्थायाः विश्वरिक्तसूचौ सम्मिलितानि।
प्रधानमन्त्री एतस्मिन् विषये हर्षं प्रकटयन् सामाजिकान्तर्जालपटले एक्स इत्यत्र उक्तवान् यत् भारताय प्रसन्नतायाः गर्वस्य च एषः विषयः अस्ति। चराईदेवजनपदे मोइदम् इत्येतानि उत्कृष्टाम् अहोम संस्कृतिं प्रदर्शयन्ति, यत्र पूर्वजान् प्रति अत्यधिक श्रद्धा परिलक्ष्यते। आशासे यत् अधिकाधिकजनाः महतः अहोम शासनस्य संस्कृतिविषये च ज्ञास्यन्ति। अहं प्रसन्नः अस्मि यत् मोइदम् इत्येतानि विश्वरिक्तसूचौ सम्मिलितानि अभवन्। असमस्य मोइदम् इत्येतानि स्थलानि यूनेस्को संस्थायाः विश्वरिक्तसूचौ सम्मिलितानि जातानि। एतद् आलक्ष्य प्रसन्नतां प्रकटयन् केन्द्रीयमन्त्री सर्वानन्द सोनोवालः प्रधानमन्त्रिणं मोदिनं प्रति कार्तज्ञं ज्ञापितवान्। तेन उक्तं यत् एतत् असमेन सह सम्पूर्णदेशाय ऐतिहासिकं क्षणमस्ति। सरायदेव मैदान हमारे 600 साल अहोम शासन काल में जो हम लोगों ने इतिहास रचना की है, आज इसी भूमि को यूनेस्को की एक कल्चरल प्रॉपर्टी के हिसाब से रिकॉग्निशन दी है। ये बहुत बड़ा स्वीकृति है, बहुत बड़ा हमारे लिए मान्यता है। तो मैं इसके लिए विशेष रूप से माननीय प्रधानमंत्री नरेंद्र मोदी जी को धन्यवाद देना चाहता हूं, असम की जनता की तरफ से, नॉर्थ ईस्ट की जनता की तरफ से। अग्निवीर योजनायाः विषये जायमानानां कुत्सितां राजनीतिमाधृत्य भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः केन्द्रीयमन्त्री च जेपी नड्डा अवदत् यत् अस्माकम् उद्देश्यम् अग्निवीराणाम् उज्ज्वलभविष्यमस्ति, परन्तु विपक्षिदलानि एतस्मिन् विषये केवलं भ्रमम् उत्पादयन्ति इति। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः तावत् अग्निवीर योजनायाः विषये महत्वपूर्णां घोषणां कृतवान्। तेन समुद्घोषितं यत् अग्निवीररूपेण देशसेवां कृतवन्तः सैनिकाः उत्तरप्रदेशारक्षीबले समायोजनस्य सौविध्यं प्राथमिकतारूपेण प्राप्नुयुः। तदर्थं निश्चितम् आरक्षणम् अस्मत्पक्षतः समुद्घोष्यते इति असौ ख्यापितवान्। अग्निवीर योजनायाः विषये विपक्षेण कुत्सितराजनीतिः न करणीया इत्यपि योगी आदित्यनाथः सबलं कथितवान्। उत्तर प्रदेश सरकार ने भी इस बात को कहा है कि अग्निवीर की योजना जैसे आगे बढ़ती है और जब ये अपनी सेवा के बाद वापस आएंगे तो हम उत्तर प्रदेश पुलिस सेवा में पीएसी में इन नौजवानों को प्राथमिकता के आधार पर समायोजन की एक सुविधा देंगे, वेटेज देंगे। उनके लिए एक निश्चित आरक्षण की सुविधा हम अपनी पुलिस में उपलब्ध करवाएंगे। एक ट्रेन मैन पावर हमें मिलेगा, अनुशासित युवा हमें मिलेगा और इसका लाभ राज्य लेने के लिए पूरी तरह हम लोग प्रतिबद्ध होंगे कि उन ट्रेंड युवाओं को हम आगे बढ़ा सकें। आईटीबीपी इत्येतस्य महानिदेशकः राहुल रसगोत्रा इत्यसौ अवदत् यत् आईटीबीपी इत्यत्र पूर्वाग्निवीराणां नियुक्त्यर्थं सज्जता जातास्ति इति। तेन उक्तं यत् पूर्वाग्निवीरेभ्यः आयुः सीमायां न केवलं शिथिलता दीयते, अपि तु शारीरिकदक्षता परीक्षायाम् अपि कथञ्चित् शिथिलता दीयते इति। भूतपूर्व अग्निवीरों को आईटीबीपी में भर्ती करने की पूरी तैयारी हो चुकी है। अग्निवीर के रूप में बल को वेल ट्रेंड और डिसिप्लिन सैनिक मिलेंगे। जैसा विदित है, भारत चीन सीमा पर सेना और आईटीबीपी के जवान कंधे से कंधा मिलाकर सीमा सुरक्षा के कार्य में लगे हैं। इसलिए ये वेल ट्रेंड अग्निवीर आईटीबीपी के लिए बहुत ही उपयोगी सिद्ध होंगे। भर्ती नियम में संशोधन के संबंध में गृह मंत्रालय की अधिसूचना पूर्व में ही प्राप्त हो चुकी है। भूतपूर्व अग्निवीरों को न केवल आयु सीमा में छूट प्रदान की जाएगी, बल्कि उन्हें शारीरिक दक्षता परीक्षा में भी छूट दी जाएगी। हमारा विश्वास है कि अग्निवीरों के आने से आईटीबीपी में एक नई ऊर्जा का संचार होगा, बल को इससे लाभ होगा। भाजपा दल शासित राज्यानां मुख्यमन्त्रिभिः सह प्रधानमन्त्री नरेन्द्र मोदी अद्य उपवेशनं कुर्यात्। उपवेशने सम्मिलितुं राज्येभ्यः दिल्ली मुख्यमन्त्रिणः आगताः सन्ति। एतस्मिन् उपवेशने वरिष्ठनेतारः अपि सहभागं कुर्युः।
राज्यसभायां केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः यूपीए एनडीए इत्यनयोः प्रशासनयोः कार्यकालस्य तुलनां कृतवान्। सहैव न्यूनतमसमर्थनमूल्यविषये सस्यानां क्रयणस्य यथायथम् आकलनानि अपि प्रस्तुतवान्। असौ यूपीए इत्येतस्य प्रशासनस्य मन्त्रिमण्डलीयं ध्यातव्यतथ्यादिकमपि प्रस्तुतवान्। शिवराज सिंह चौहानः उक्तवान् यत् कांग्रेस दलं विपक्षजनाः च न केवलं कृषकाणां नाम्ना राजनीतिं कर्तुम् इच्छन्ति, परन्तु प्रधानमन्त्रिणः नेतृत्वे वयं लाभप्रदव्यापाररूपेण परिवर्त्य कृषकाणाम् आयं द्विगुणितं कर्तुं सर्वसम्भवप्रयासान् विधास्यामः इति। उत्तरप्रदेशस्य उपमुख्यमन्त्री केशवप्रसाद मौर्यः समाजवादी पार्टी इति दलस्य प्रमुखस्य अखिलेश यादवस्य वक्तव्यम् आलक्ष्य प्रत्युत्तरितवान्। तेन उक्तं यत् अखिलेश यादवः पश्चवर्ती वर्गीयाणां दलितानां च सर्वदा विरोधी एव अस्ति। अखिलेश यादव जी पिछड़ों के, दलितों के सदा विरोधी रहे हैं और वह स्वयं कांग्रेस पार्टी की मोहरा है। भारतीय महिला क्रिकेट दलम् एशिया चषक प्रतियोगितायाम् अन्तिमचक्रे प्रविष्टवत्। भारतीयदलेन उपान्त्यचक्रे बांग्लादेशदलं 10 स्तोभैः पराजितम्। स्पर्धायां बांग्लादेशदलेन पणकं विजित्य आदौ क्रीडनाय निर्णयः स्वीकृतः आसीत्। बांग्लादेशदलेन 20 कन्दुकक्षेपचक्रेषु 8 स्तोभानि पुरस्सरं 80 धावनाङ्काः एव समर्जिताः। भारतीयदलेन तावत् लक्ष्यं सरलतया आसादितं। तावदद्य एशिया चषकप्रतियोगितायाः निर्णायके द्वन्द्वे भारत-श्रीलङ्कादलयोः भवेत् स्पर्धा। द्वितीयोपान्त्यचक्रे श्रीलङ्कादलेन पाकिस्तानदलं तत्र 3 स्तोभैः पराजितमासीत्। प्रियदर्शकाः, वार्तावल्याः नवाङ्कस्य प्रसारणम् अद्य भवन्तः सायं 6:30 द्रष्टुं शक्नुवन्ति। पश्यन्तु अद्य प्रसारयिष्यमाणस्य अङ्कस्य प्रचारचलच्चित्रम्। दुर्गाण्यति तरन्ति ते वेदों में, पुराणों में जो लिखा है, गूढ़ रहस्य जैसा आज है, उसको बाहर निकालने के लिए प्रयोग करने चाहिए। पापनाशं परेशं गजेन्द्रस्य कृत्यं वसानं दुर्गाण्यति तरन्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।